शुक्रवार साक्षात शुक्र का दिन है। जिस व्यक्ति की कुंडली में शुक्र बलवान होता है, उसे इस संसार के हर सुख, हर धन और हर आकर्षण के लिए तरसना नहीं पड़ता। वह सब उसके पीछे दौड़े चले आते हैं। आज कर्म वेदिका पर मैं आपको भृगुनंदन शुक्र का वो अमोघ मंत्र देने जा रही हूँ, जो आपके आभा मंडल को इतना चुंबकीय बना देगा कि लोग और धन आपकी ओर खींचे चले आएंगे। तो आइए मेरे साथ 108 बार इस महामंत्र का श्रवण कीजिए। ॐ हिमकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं शुक्रमाहवाम्यहम्। ॐ श्री शुक्राय नमः। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय। नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। ॐ मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसिद्धमक्षमालिनं समस्तशास्त्रार्थनिधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। शुक्र की यह दिव्य ऊर्जा अब आपके जीवन में सक्रिय हो चुकी है, लेकिन याद रखें, अगर आपकी कुंडली में शुक्र किसी पाप ग्रह के साथ पीड़ित है तो केवल मंत्र जाप से स्थायी सफलता मिलना कठिन होता है। जब तक आप अपनी पत्रिका के उस मूल दोष को हटाकर सही शुक्र कर्म नहीं करेंगे, तब तक दरिद्रता आपका पीछा नहीं छोड़ेगी। अपनी पत्रिका का सटीक विश्लेषण और अपने जीवन की बंद लग्जरी खोलने का सही मार्ग जानने के लिए एक बार स्क्रीन पर दिख रहे नंबर पर संपर्क अवश्य कीजिए। आज का यह मंत्र आपके जीवन में अपार आकर्षण और धन संपत्ति लेकर आए। मिलते हैं अगले वीडियो में, तब तक के लिए अपना और अपनों का ख्याल रखिए। राधे राधे, जय श्री कृष्ण।